सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। शान्तिप्राप्तेः मार्गः। कश्चन राजा शान्तियुतं जीवनं कर्तुम् इच्छति स्म, किन्तु तदर्थं कः मार्गः इति सः न जानाति। तस्मात् सः भटान् आज्ञापितवान्। सर्वत्र अटित्वा महात्मनां दर्शनं कृत्वा शान्तियुक्तजीवनस्य मार्गं ज्ञात्वा आगच्छन्तु इति। राजाज्ञां पुरस्कृत्य बहवः भटाः विविधाः दिशः उद्दिश्य प्रस्थिताः। तेषु अन्यतमः भटः कुत्रचित् वृक्षस्य अधः शान्तमुद्रया उपविष्टवन्तं तेजस्विनं सन्यासिनम् अपश्यत्। सः अश्वात् अवतीर्य सन्यासिनं नमस्कृत्य राज्ञः अपेक्षाम् अश्रावयत्। सः शान्तिमार्गः अन्तरङ्गे भवति। भवतः राज्ञः अन्तः अपि अस्ति सः। राजानम् एतदेव वद इति अवदत् सन्यासी। भटः प्रतिगत्य राजानम् एतदेव अवदत्, किन्तु राज्ञा एतस्य तात्पर्यं न अवगतम्। अतः सः स्वयमेव प्रस्थाय तं सन्यासिनम् उपसर्प्य विनयेन नमस्कृत्य तस्य वचनस्य तात्पर्यम् अपृच्छत्। शान्तिमार्गस्य अन्वेषणं न बहिः करणीयम्। बाह्यान्वेषणात् प्राप्तः मार्गः बाह्यशोभामात्रं वर्धयेत्। जलप्राप्त्यर्थं यथा भूमौ खननं क्रियते तथा अन्तरङ्गे शोधनं करणीयम्। तदा एव शान्तिः प्राप्येत इति विवृतवान् सन्यासी। तदा राजा पुनः प्रार्थितवान्, अन्तरङ्गशोधनस्य सोपानानि कानि इति विवृणोतु भवान् कृपया इति। सन्यासी पुनः अवदत्, आदौ किरीटं, कीर्तिः, राजत्वम् इत्यादीनाम् अपनयनं चिन्तय। ते च शुष्कमृत्तिका इव। ततः पुंस्त्वादिकम् अपि पार्श्वे स्थापय। तस्मात् आर्द्रमृत्तिकाकारणतः भूमिः खननार्हतां यथा प्राप्नोति तथा भवतः अन्तरङ्गमपि परिशोधनार्हतां प्राप्नोति। ततोऽग्रे अभावात्मकचिन्तनानि दूरीकरणीयानि। भावात्मकचिन्तनानि अधोऽधः खननं संकेतयन्ति। ततोऽग्रे स्वस्य अभिज्ञानम्, अस्तित्वम् इत्यादीनामपि विलयः चिन्तनीयः। सा च स्थितिः साधिता चेत् स्फटिकनिभं परिशुद्धं जलम् इव शान्तिसन्तोषसन्तृप्त्यादयः प्राप्यन्ते। एतस्यां स्थितौ यावत् तिष्ठेम तावत् शान्त्यादयः अपारप्रमाणेन प्राप्यन्ते। सततप्रयासेन निरन्तराभ्यासेन च सा स्थितिः वेगेन प्राप्तुं शक्या। आदौ तस्याः स्थितेः प्राप्त्यर्थम् अधिकप्रयासः करणीयः, किन्तु गच्छता कालेन अभ्यासबलात् सा शीघ्रमेव प्राप्यते इति। अस्तु, भवदुक्तेन क्रमेण साधनां करिष्यामि इति उक्त्वा सन्यासिनः पुनः नमस्कृत्य ततः निर्गतवान् राजा।